राम भरताग्रज राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणं मनसा स्मरामि श्रीरामचन्द्रचरणं भजसा गृह्णामि श्रीरामचन्द्रचरणं शिरसा नमामि श्रीरामचन्द्र माता रामो मत्सिता रामचन्द्रः स्वामी रामो मत्सकारामचन्द्रः सर्वस्वमी रामचन्द्रोदयालो नान्यं जानेन जाने। पुरतो मारुत्तिरस्य तं वन्दे रघुनन्दनम् लोकाभिरामं प्रणरङ्गधीरं राजीवनेत्रं भगुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं हितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुतमुख्यं श्रीरामदूतं शरणं प्रपद्ये